Har- Hare Krishna. So let us chant Shri Shri Guru Ashtaka, prayers to the Guru, which is chanted every day in the Mangal Arati in all the ISKCON temples. The name of the book is Stavamrita Lahari by Vishwanatha Chakravarti Thakur, a great devotee of Krishna. संसार दावा नललीढलोक त्राणाय कारुण्य घनाघनत्वं प्राप्तस्य कल्याण गुणार्णवस्य वन्दे गुरु श्रीचरणारविन्दम् महाप्रभो कीर्तन नृत्य गीत वादित्रमाद्यान् मनसोरसेन रोमाञ्चकम्पश्रुतरङ्गभाजो वन्दे गुरु श्रीचरणारविन्दम् श्री विग्रहाराधन नित्य नाना श्रृंगार तन्मंदिर मार्जनादौ युक्तस्य भक्तांश नियुञ्जतोऽपि वन्दे गुरु श्रीचरणारविन्दम् चतुर्विधा श्री भगवत प्रसाद स्वाद्वन्न तृप्तान् हरिभक्त संघान् कृत्वैव तृप्तिं भजत सदैव वन्दे गुरु श्रीचरणारविन्दम् श्री राधिका माधवयोरपार माधुर्य लीला गुणरूप नाम्नां प्रतिक्षणा स्वादन लोलुपस्य वन्दे गुरु श्रीचरणारविन्दम् निकुञ्जयूनो रतिकेली सेध्यै यायालिभिर्युक्तेरपेक्षणीया तत्रातिदाक्ष्यात् अतिवल्लभस्य वन्दे गुरु श्रीचरणारविन्दम् साक्षाद्धरायित्वेन समस्तशास्त्रे उक्तस्तथा भाव्यत एव शब्दिः किन्तु प्रभोर्य प्रिय एव तस्य वन्दे गुरु श्रीचरणारविन्दम् यस्य प्रसादात् भगवत् प्रसादो यस्य प्रसादात् न गति कुतोऽपि ध्यायन्स्तुवंस्तस्य यशस्त्रिसन्ध्यां वन्दे गुरु श्रीचरणारविन्दम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे।